श्री श्रीलक्ष्मी अष्टोत्तरशतनामावली ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ओम सुरभ्ये नमः ओम परमात्मिकाये नमः ओम वाचे नमः ओम पद्मालयाये नमः ओम पद्माये नमः ओम शुचये नमः ओम स्वाहाये नमः ॐ स्वधाय नमः ॐ सुधाय नमः ॐ धन्याय नमः ॐ हिरण्मयै नमः ॐ लक्ष्मी नमः ॐ नित्यपुष्टायै नमः ॐ विभावत्यै नमः ॐ आदित्यै नमः ॐ दित्यै नमः ॐ दीप्तायै नमः ॐ वसुधायै नमः ॐ वसुधारिण्यै नमः ॐ कमलायै नमः ॐ न्ताय नमः ॐ कामाक्षे नमः ॐ क्रोधसम्भवायै नमः ॐ अनुग्रहप्रदायै नमः ॐ बुद्धये नमः ॐ अनघायै नमः ॐ हरिवल्लभाये नमः ॐ अशोकायै नमः ॐ अमृताय नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ओम पद्म नमः ओम पद्महस्ताये नमः ओम पद्माक्षे नमः ओम पद्मसुंदर्ये नमः ओम पद्मोद्भवाय नमः ओम पद्ममुखे नमः ओम पद्मनाभ प्रियाये नमः ओम रमाये नमः ओम पद्ममालाधराये नमः ओम देव्ये नमः ओम पद्मिन्ये नमः ओम पद्मगंधिन्ये नमः ओम पुण्यगंधाये नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्दिरायै नमः ॐ इन्दुशीतलायै नमः ॐ आह्लादजनन्यै नमः ॐ पुष्ट्ये नमः ॐ शिवायै नमः ॐ शिकर्त्रे नमः ॐ सत्ये नमः ॐ विमलायै नमः ॐ विश्वजनन्ये नमः ॐ तुष्ट्ये नमः ॐ दिद्र्यनासिन्ये नमः प्रीति पुष्करिन्ये नमः ॐ शांताये नमः ॐ शुक्लमाल्यांबराये नमः ॐ श्रीयै नमः ॐ भास्करये नमः ॐ बिल्वनिलयाये नमः ॐ वरारोहायै नमः ॐ यशस्विन्यै नमः ॐ वसुन्धरायै नमः ॐ उदाराङ्गायै नमः ॐ हरिण्ये नमः ॐ हेममाळिन्ये नमः ओम धनधान्य कर्ते नमः ओम सिद्धये नमः ओम श्रैन नमः ओम शुभप्रदाये नमः ओम रूपवैश्मगतानन्दाये नमः ओम वरलक्ष्मी नमः ॐ वसुप्रदायै नमः ॐ शुभायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयाय नमः ॐ जयायै नमः ॐ मङ्गलादेव्यै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुपत्नी नमः ॐ प्रसन्नाक्षै नमः ॐ नारायणसमाश्रितायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रववारिण्यै नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नाय नमः ॐ भुवनेश्वर्यै नमः